ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्मोदन्ति प्रचोदयात् श्रीगणपति ॐ भद्रं करणेभि शुनयाम देवा भद्रं पश्येमाक्षिभिजत्राः स्थिरे रङ्गे सुष्टु वा सस्तनुभिवशे मदेवहितं यदायु स्वस्तिद्रो वृदवा स्वस्ति न पूषा विश्व स्वस्ति न स्वस्ति स्वस्तिनो बृहस्पति दधाथु ओम शांति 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 ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मा स् नित्यं ऋतं वच्मि सत्यं वच्मि त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चार्तार्थ अवपुरस्तार्थ अव उत्तरार्तार्थ अवदक्षिणार्तार्थ अवचोधार्तार्थ अवधारार्तार्थ सर्वतो मां पाहि पाहि समन्तात् त्वं वाण्मयस्त्वं चिन्मयस्त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वैलेमिष्यति

त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वम् अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्य गणादिं पूर्वमुच्चाय वर्णादि तदनन्तरम् अनुस्वार परतर अर्धे तुलसितं तारेण रुद्र एकत्वमनुस्सरूपं गकारपूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुररुत्तररूपं नादःसन्धानं सहितासन्धिः सेषा गणेशविद्या गणकऋषिः गायत्री छन्दः गणपतिर्देवता ॐ गणपतये गन, नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्मोदन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदच्च वरदेहस्ते बिभिर्भ्यानमूषकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तागन्धानुलित्पाङ्गम् रक्तपुष्पेषु पूजितं भक्तानुकुम्पिनं देवं जगत्कारणं मञ्चुतम् आविर्भूर्तसुष्ट्याडो प्रकरते पुरुषात्मरम् एवं ध्यायति यो नित्यं योगिना वरः नमो भ्रातपते नमो गणपतये नमो प्रमतपते नमस्तेऽस्तु लम्बोदरायकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः फलश्रुति एताथर्वशेषयोधीते सः ब्रह्मभूयाय कल्पते स सर्वते सुखमेधते स सर्वविघ्नैर्यबाध्यते स पञ्चमहापापप्रमुच्यते सायं अधियानो दिवसकृतं पापं नाशयति प्रातृधियानो रात्रिकृतं पापं नाशयति सायं अपोपो भवति सर्वात्रि अपो विघ्नो भवति धर्मार्थकाममोक्षञ्च विन्दति इदमथर्वशीशामनदेवं यो यदि मोहादास्यति स पापयान् भवति सहस्रवर्तनात् यं यं काममधीते तं तं तामननि अनेन गणपती अभिषिञ्चति स वाग्मी भवति चाथुर्थ्यां मनुक्षणं जपति स विद्यावान् भवति एथं विधेति न बिभेति कदाचनेति यौ दुर्वाकुरो यजति ये सर्वेश्वानोपो भवति यो लार्जो यजति स यशोवान्वती भवति, यो मोदक सर्वलभते स सर्वलभते, अष्टो ब्राह्मण अष्ट्रह्मण सूर्यवर्चस्वे भवति, सूर्यग्रहे महानद्या प्रतिमा सिंधो सिद्ध मंत्रो भवति महाविज्ञार्त प्रमुच्यते महादोषार्थ प्रमुच्यते महापापार्थ प्रमुच्यते स सर्व विद्या भवति स सर्व विद्या भवति एवम वेदायतोपि नियतोपनिषितं ओम भद्रं करणेभि श्रुण्याम देवा भद्रम पश्ये स्थिरे रङ्गे सुष्टु वा सस्तनुभिवशेमदेवहितं यदायु ॐ स्वस्ति न इन्द्रो वृदशवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्ठनेमि स्वस्ति नो बृहस्पति दधार्थु ॐ शान्ति शान्ति शांति ही yes.